विषया आपो भवन्तु पीतये तयोरभिस्रवन्तु नः। ॐ प्राचीदिरग्निरधिपतिरसितो रक्षितादित्यादिशवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईश्वरभ्यो नमः तेभ्यो अस्तु। योऽस्मान् दैष्ठ्यं वयं विस्मस्तं भोजं वेदमः। ॐ दक्षिणादिग्रोधिपतिस्थिरस्थिराजितेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईश्वरभ्यो नमः तेभ्यो अस्तु। योऽस्मान् दैष्ठ्यं वयं विस्मस्तं भोजं वेदमः। ॐ यदीचीदिवरुणोऽधिपतिः त्रिरापुरक्षितान्नमिषवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईश्वरभ्यो नमः तेभ्यो अस्तु। योऽस्मान् दैष्ठ्यं वयं विस्मस्तं भोजं वेदमः। ॐ मुदीचीदिसोमोऽधिपतिः सजो रक्षिताश्रमीशवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईश्वरभ्यो नमः तेभ्यो अस्तु। योऽस्मान् दैष्ठ्यं वयं विस्मस्तं भोजं वेदमः। ॐ ध्रुवादिविष्णुरधिपतिः कल्माषगीवो रक्षितादिहृदयशवः तेभ्यो नमो धिपतिभ्यो नमो रक्षितृभ्यो नमः ईश्वरभ्यो नमः तेभ्यो अस्तु। योऽस्मान् दैष्ठ्यं वयं विस्मस्तं भोजं वेदमः। ॐ बृहस्पतिरधिपतिः श्रीरुद्रो